to welcome you all this evening. We have a line up. Bhagavan Shri Satya Sai Baba, our divine mother, our one true friend, our pillar of strength, courage, and our everything. Distinguished guests, respected elders, parents, brothers and sisters, a loving Sairam to you all. We are gathered here today to celebrate the advent of our Lord Sai amongst us. It is our greatest blessing to be able to pay homage to the embodiment of selfless love, our dearest Satya Sai. We commence this evening's program with Omkar and the chanting of the Veda. प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती वीणावित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्रश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पति ददातु ॐ शान्ति शान्ति शान्तिः ॐ मतपुरुषो ह वै नारायणो कामयज प्रजासृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च कंवायुर्ज्योतिरापपृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणात् देवसमुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकदा समवरत्तदेकतोमिति यमुत्वामुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपाशतः वैकुण्ठभुवनलोकं कमिष्णति तदिदं परं पुण्डरीकं विद्यानगरं तस्मात् तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकार परब्रह्मो एतदर्वै शिरो योतीते प्रातरति यानो रात्रिकृतं पापं नाशयति सायमदि यानो दिवसकृतं पापं नाशयति स्वाद्यं दिनमादित्याभिमुखो धिया
पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायणः सायुज्यमवाप्नोति नारायणः सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुगो परेण नाकं निहितं गुहायां विभ्राजभेदत्यतयो विशन्ति वेदान्तविद्यान् सुनिश्चितार्थ सन्न्यासयोगाग्रतयः शुद्धसद्भाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे तद्रं विपापं परमेश्मभूतं यत्पुण्डरीकं पुरमद्य सर्गस्थं तद्राविदर्नं गगनं विशोकस्तस्मिन् यदञ्जस्तदुपासि गव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परसमगेश्वरः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण मगे मगेशा गो ब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु